माया परमात्मा देवता। ह्रां बीजं, ह्रीं शक्तिः, ह्रूं कीलकं। श्रीविष्णुमाया प्रसादसिद्ध्यर्थे जपे विनियोगः। ह्रामित्यादिषडङ्गन्यासः। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। ध्यायेत् उमापतिकूलिवागाभाग्यपुत्रम् वेत्रोज्ज्वलत्करतलं नयनाभिरामम् विश्वरूपवश्यगात्रं महिषवाहनं वाञ्छितार्थ।